चन्द्राभिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम् अस्तु पूर्वान्द्रमद्यां हस्तिनादप्रबोधिनीं श्रियं देवी मुहमये श्रीर्मां देवी सुताम् प्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहपये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि स्वसुनारूपमन्यस्य मयि श्रीस्तयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिरीतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां यस्करणीं यष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यस्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यस्करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्यां विनिदेयं पुरुषाणः यः शुचिप्रयतो भूत्वा भूयायाजमन्वहन् सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्।